मनबोधिजा पुनन्तु विश्व आजवः जातवेद ब्रह्मावाजिनः वदन्ति सः तो वै अधर्यो स्यातेया गोमं वावहरन् सर्वाभ्यः हरे एतेति स्वाहा इति आह मनुष्येभ्यः एव एतेन करोति मनसे स्वाहा इति आह पितृभ्य इति पितृभ्यः एव एतेन करोति दिवे स्वाहा सूर्याय स्वाहा इति आह देवेभ्यः एव एतेन करोति एतावती वै देवताः ताभ्यः एवायनं सर्वाभ्यः उपावहरतीत्युपहरति पुरावाचः प्रवदितो प्रातरुणवाकमिति प्रातः उपाकरोतीत्युपकरोति यावती एव वाग्ताम् अवेदे रुन्धे अपः अग्रे व्याहरति यज्ञः यज्ञम् एव अभीति वाचोः वीति सर्वाणि छन्दागंसे अन्विति आहा बसवः वै छन्दागंसि पशून् एव अवेति रुन्धे एकाग्रतया तेजस्कामस्य तेजः कामस्य परीति दध्याते दृष्टुभा इन्द्रियकामस्येति इन्द्रियकामस्य जगत्या पशुकामस्येति पशुकामस्य अनुष्टुभेत्य नो शुभा प्रतिष्ठा कामस्येति प्रतिष्ठा कामस्य पङ्क्त्या यज्ञकामस्येति यज्ञकामस्य विराजेति विराजा अन्नकामस्येत्यन्नकामस्य शृणोतु अग्निः संविधाः हवं मेहे इति आहारविद्रप्रसोदगिति समित्रे प्रसोदः एव देवताभ्यः निवेद्येति निवेद्य अपः अच्छायेति अपः ईशाहोदः इति आहायिषिताम् कर्मा क्रियते मैत्रावरुणस्येति मैत्रावरुणस्य तमसा ध्वर्यमिति तमसा अध्वर्यो एति द्रवा इति आहा मित्रावरुणामिति मित्रावरुणो वै अपां नेतारो ताभ्याः एवायेनाः अच्छायेति देवीः आपः अपाहं नपात् इति आह आहुत्येत्याहुत्याः एवायेनाः निष्क्रियेति निःक्रियाति अथो इति हविष्कृतानामिति हविः कृतानाम् एव अभिकृतानामित्यभिकृतानां ब्रह्मादिकार्षी असि इति आह समलम् एव आसा अपेति प्लावयति समुद्रस्य वः अक्षित्यै उदिति नये इति आह तस्माद् अद्यमानाः पीयमानाः आपः न क्षीयन्ते योनिः वै यज्ञस्य चात्वानौ यज्ञः वसुदेवरेः होतृचमसमिति होतृचमसं स मैत्रावरुणचमसमिति मैत्रावरुणचमसं स सग्स्पर्शेति सां स्वस्य वसदेवरेः व्यानयतीति व्यानयति यज्ञस्य
सयोनित्वायेति सयोनित्वाय अथो इति स्वात् एवायेनाः योनि प्रेति जनयति अध्वर्यो इति अवेः अपाः इति आह उदायीम् अनन्नमुः उदायिमाः पश्य इति वावा एतत् आह यदि सोम इत्यग्ने सोमा जुहोति यदि उक्षः परिधौ परिधौ नीतिमास्ति यदि अधिरात्र इत्यधिरात्रः यजो वदन्ने प्रेति पद्यते यज्ञक्रतूनामिति यज्ञक्रतूनां व्यावृत्या इति आवृत्यै प्रसवैति प्रसवे इति ग्रावाणां येति दत्ते प्रसोद्या इति प्रासोतिः अश्विनोः बाहुभ्यामिति बाहुभ्याः इति आह अश्विनौ हि देवानाम् अध्वर्यो इति आस्ताम् पूष्णः हस्ताभ्या इति आह यत्यै पशवः वै सोमः व्यानैरिवि अनः उपागुंसु सवनहित्युपागुंसु सवनः यते उपागुंसु सवनमित्युपागुंसु सवनम् अभीति मिमीते ज्ञानमिति वि अनम् एव पशुषु दधाति इन्द्राय स्वाहा इति मिमीतेः इन्द्राय हि सोमः क्रियत इत्या क्रियते पञ्चकृतः यजुषा मिमीते पञ्च क्षरेति पञ्च अक्षरा पङ्क्तिः पाङ्क्तः यज्ञम् एव अवेति रुन्धे पञ्च कृत्वः तूष्णे दशसमिति पद्यन्ते दश क्षरेति दश अक्षरा विराटिति विराट अन्नं विराटिति विराट विराजेति विराजाः एव अन्नाद्यमित्यन्नाद्यम् अवेति रुन्धे स्वात्राः स वृत्रतुर इति वृत्रातुरः इति आह एषः वै अपां सोमपीठ इति सोम पीठः यः एवं वेद न अप्सित्य पुरुषो आर्तिं येति रक्षति यते ते सोमादिवि ज्योतिः इति आह एवायेनं लोकेभ्यः समिति भरति राजा दिशः अभीति अध्यायते सः दिशः अनुप्रेति अभिजते प्राक् अपाक उदक अधराक इति आह दिग्भ्यैति दिगेभ्यः एवायेनं समिति भरति अथो इति दिशः एव अस्मि अवेति रुन्धे अम्बानीतीश्वरा इति आह कामुकाः स्त्रियः भवन्ति यः एवं वेदायते ते सोमा अदाभ्यम् नाम जागृवीति आह एषः वै सोमस्य सोमपीठैति सोमपीठः यः एवं वेद न सौम्याम् आर्तिं येति रक्षति घ्नन्ति वै एतत् सोमं यत् अभिसन्वन्तीत्यभिसन्वन्ति अगुंसून् अभिति गृह्णाति त्रायते येवायेनं प्राणा इति प्राणाः वै अगुंसवः पशवः सोमः अगुंसून् पुनः अपीति सृजति प्राणानिति प्राणान् एव पशुषु दधाति द्वौ द्वाविति द्वौ द्वौ अभिति सृजति तस्मात् द्वौ द्वाविति द्वौ द्वौ प्राणा इति प्राणाः प्राण इति प्राणः वै एषः यत् उपागुंसुरित्युपागुंसुः यद् उपागस्वग्रा इत्युपागुंसो अग्राः ग्रहाः गृह्यन्ते प्राणमिति प्राण एव प्रेतीयन्ते अरुणः अरुणः स्मा आह औपवेशिरित्योपवेशिः प्रातः सवनैति प्रातः सवने एव अह
यज्ञं समिति स्थापयामि तेन ततः सग्निश्चितेन दिशांशितेन चरामि इति अष्टौ कृतः अग्रे अभीति शृणोति अष्टाक्षरेत्यष्टा अक्षराः गायत्री गायत्रं प्रातःसवनमिति प्रातः सवनं प्रातःसवनमिति प्रातः सवनम् एव तेन आप्नोति एकादश कृत्वः द्वितीयम् एकादशाक्षरेत्येकादश अक्षराः पृष्ठभं माध्यं दिनं सवनं माध्यं दिनम् एव सवनम् तेन आप्नोति द्वादश कृत्वः तृतीयं द्वादशाक्षरेति द्वादश अक्षराः जगति जागतं तृतीयसवनमिति तृतीयसवनं तृतीयसवनमिति तृतीयसवनम् एव तेन आप्नोति येषां भावावासः यज्ञस्य सख्यस्य यमिति श्रीगुरुवाच अस्कन्दाय अस्कन्द हि तत् यत् यज्ञस्य सख्यस्य दस्ते दिशम् सिदस्य स्कन्दते अधो इति खलु आहुः गायत्री वावा प्रातःसवन इति प्रातः सवनेन अतिवाद इत्यतिवादे इति अनतिवादुक इत्यनतिवादुकः येन भ्रातृयः भवति यः एवं वेद तस्मात् अष्टावष्टावित्यष्टौ अष्टौ कृत्वा भिषुत्यमित्यभिषुत्यम् ब्रह्मवादिनगिति ब्रह्मवादिनः वदन्ति पवित्रवन्त इति पवित्रवन्तः अन्ये ग्रहाः लिख्यन्ते किं पवित्र इति किं पवित्रः उपागुंसुरित्युपागुंसुः इति वाक्पवित्र इति वाके पवित्रः इति ब्रूयाते वाचः वदये भवस्वावाजिन्ने इति आहावाचा सेवायेनं भवयति वृष्णः अगुंसोभ्यामित्यगुंसोभ्यामिति आहा वृष्णः हि एतौ अगुंसो इति सोमस्य गभस्तिपूतैति गभस्तिपूतः इति आहा गभस्तिना हि येन पवयति देवः देवानां पवित्रम् असि इति आहा देवः हि एषः सन् देवानां पवित्रम् येषां भागः असि तेभ्यः इति आहा येषां हि एषः भागः तेभ्यः येनं गृह्णाति स्वाङ्कृतः असि इति आहा प्राणमिति प्राणम् देवास्वाम् अकृता मधुमती मधुमतिः नः इषः कृधि इति आहा सर्वम् एव अस्मै इदं स्वदयति विश्वेभ्यः त्वा इन्द्रियेभ्यः दिव्येभ्यः पार्थिवेभ्यः इति आहा उभयेषु एव देवमनुष्येष्विति देवमनुष्येषु प्राणानिति प्राणानि दधाति मनः त्वा अष्टो इति आहा एव अच्युतेः उरु अन्तरिक्षम् अन्विति इति आहा अन्तरिक्षदेवत्य इत्यन्तरिक्षदेवत्याः हि प्राणगिति प्राणः स्वाहा त्वा सुभव इति सुभवः सूर्याय आहा प्राणा इति प्राणाः वै स्वभवत इति स्वाभवसः देवाः तेषु एव परोक्षमिति परः जुहोति देवेभ्यः त्वा मरीचिपेभ्य इति मरीचिपेभ्यः इति आहा आदित्यस्य वै रश्मयः देवाः मरीचिपा इति मरीचिपाः तेषां तत् भागधेयमिति भागधेयम् तान् एव तेन प्रीणाति यदि कामयेत वर्षुकः पर्जन्यः स्यात् इति नीचास्तेनानीति मृज्जाते वृष्टिम् एव नीति यच्छति यदि कामयेत अवर्षुकः स्यात् इति उत्तानेन चतुतानेन नीति मृज्याते वृष्टिम् एव उदिति यच्छति यदि अभिचरेदित्यभिचरेत् अमं होष्यामि इति ब्रूयाते आहुतिमित्याहुतिम् एव येनं प्रेप्सन्निति प्राईप्सन् यदि दूरे स्यात् येति तमितो तिष्ठेते प्राणमिति प्राण एव अस्य अनुगत्येत्यनुगत्य हन्ति यदि अभिचरेदित्यभिचरेत् अमुष्यात् वा प्राणेति प्राणे
साधयामि इति साधयेत् असन्नः वै प्राण इति प्राणः प्राणमिति प्राण एव अस्या साधयति षट्भिरिति षट्भिः अगुंसुभिरित्यगुंसुभिः पवयति षट् वै ऋतवः ऋतुभिरित्यृतुभिः एव येनं पवयति त्रिः पवयति त्रयः इमे लोकाः येभिः एव येनं लोकैः पवयति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् त्रयः पशूनां हस्तादाना इति हस्तादानाः इति यत् उपागुंसमित्युपागुंसौ हस्तेन विगृह्णातीति विगृह्णाति तस्मात् त्रयः पशूनां हस्तादाना इति हस्ता आदानाः पुरुषः हस्ती मर्कटः देवाः वै यत् यज्ञे अकुर्वता तत् असुराः अकुर्वता ते देवाः उपागुंसामित्युपागुंसौ यज्ञां सख्यस्थाप्यमिति स्थाप्यम् अवश्यन्नेताम् उपागुंसामित्युपागुंसौ समिति अस्थापयन् ते असुराः वज्रम् उद्यत्येत्युतो यत्या देवा अभीति आयन्ता ते देवाः बिभ्यतः इन्द्रहूपेति अधावन्नेताम् इन्द्रान्तर्यामेनेत्यन्तः यामेन अन्तः अधत्ता तत् अन्तर्यामस्येत्यन्तः यामस्य अन्तर्यामत्वमित्यन्तर्यामात्वां यत् अन्तर्याम इत्यन्तः यामः गृह्यते भ्रातृव्यान् एव तद् यजमानः अन्तः धत्ते अन्तः ते दधामि द्यावा पृथिवी इति द्यावा पृथिवी अन्तः उरो अन्तरिक्षम् इति आहायेभिः एव लोकैः यजमानः भ्रातृजान् अन्तः धत्ते ते देवाः अमन्यन्त इन्द्रः वैदम् अभूत् यत् भयान् स्मः इति ते अब्रुवन् मघवन्निति मघवन् अन्विति नहायेति भजा इति सजोषा इति सजोषाः देवैः अवरैः परैः च इति अब्रवीत् ये च एव देवाः परे ये च अवरेतान् उभयान् अन्वा भजतित्यनो भजते सजोषा इति सा जोषाः देवैः अवरैः परैः च इति आह ये च एव देवाः परे ये च अवरेतान् उभयान् अन्वा भजतीत्यनो भजति अन्तर्याम इत्यन्तः यामे मघवन्निति मघवन्ने मादयस्व इति यज्ञात् एव यजमानं न अन्तः यदि उपयाम गृहीत इत्युपयाम गृहीतः असि इति आह अपानस्येत्यपानस्य धृत्वैः यत् उभौ अपवित्रौ गृह्ये जाता प्राणमिति प्राणम् अपान इत्यपानः अनुनीति ऋच्छेते प्रमायुक इति प्रामायुकः स्यात् पवित्रवानिति पवित्रवान् अन्तर्याम इत्यन्तः यामः गृह्यते दुःखप्रशमन अलमेल् मंग दुष्ट संहारिणि अलमेल् मंग शक्ति स्वरूप अलमेल् मंग दान्त स्वरूपिणि अलमेल् मंग अलमेल् मंग पाहि हरि प्रिये अलमेल् मंग पाहि मां पाहि अलमेल् मंग
प्राणापानाविति प्राणापानौ वै एतौ यते उपागस्व स्वन्तर्यामामित्युपागुंसो अन्तर्यामौ व्यान इति वि अनः उपागुंसो सवन इत्युपागुंसो सवनः यं कामयेत प्रमायुक इति प्रामायुकः स्याते इति असर्गस्पृष्टावित्यसंस्पृष्टौ तस्य साजगेते व्यानेनेति वि अनेन एव अस्य प्राणापानाविति प्राणापानौ वीति छिनत्ति ताजगे प्रेति मीयते यं कामयेत सर्वम् आयुः यात् इति सर्गस्पृष्टाविति संस्पृष्टौ तस्य साधयेते व्यानेनेति वि अनेन एव अस्य प्राणापानाविति प्राणापानौ समिति तनोति सर्वम् आयुः इति वाक् वै एषा यते ऐन्द्रवायव इत्यैन्द्रवायवः यते ऐन्द्रवायव ग्रा इत्यैन्द्रवायव अग्राः ग्रहाः गृह्यन्ते प्राणमिति प्राणम् वाचौ देव अनुप्रेति गन्ति वायुं देवाः अब्रुवन् राजानं हनामा इति सः अब्रवीत् वरं वृणैः मदग्रा इति मते अग्राः एव महाग्रह ऋक्ष्यान्तैः इति तस्मात् ऐन्द्रवायवाग्रा इत्यैन्द्रवायव अग्राः ग्रहाः ऋक्ष्यन्ते तम् अघ्रन् सः तं देवाः न उपेति अदृष्णवन्ने देवायो अब्रुवन् इमं नः स्वदया इति सः अब्रवीत् वरं वृणैः मद्देवत्यानीति मद्देवत्यानि एव महापात्राणि उच्चान्तैः इति तस्मात् नानादेवत्यानीति नानादेवत्यानि सन्ति वायव्यानि उच्यन्ते तं येभ्यः वायुः एव अस्वदयते तस्मात् यत् पूयति तदेव प्रभादेवीति सृजन्ति वायुः हि तस्य पवैता सुवैता तस्य विग्रहणमिति विग्रहणं न सा अदितिः अब्रवीत् वरं वृणैः अथ मया अवीति गृह्णीत्वं मद्देवत्या इति मद्देवत्या एव वः सोमाः सन्नाः असन् इति उपयाम गृहीत इत्युपयाम गृहीतः असि इति आह अदितिदेवत्या इत्यदिति देवत्याः तेन यानि हि दारुमयानीति दारुमयानि पात्राणि अस्यैतानि योनेः सम्भूतानीति सम्भूतानि यानि मृण्मयानीति मृतमयानि तानि अस्ति तस्मात् एवम् आह वाक् वै पराची अव्याकृतेत्यवि आकृताः अवदत् ते देवाः इन्द्रम् अब्रुवन् इमां नः वाचं व्याकुर्विति वि आकुरु इति सः अब्रवीत् वरं वृणैः मह्यं च एव एषः वायवे च सः गृह्यातैः इति तस्मात् ऐन्द्रवायवैत्यैन्द्रवायवः सः गृह्यते ताम् इन्द्रः मध्यतः अवक्रम्येत्यवक्रम्य व्याकरोदिति वि आकरोत् तस्मात् इयं व्याकृतेति वि आकृता वाग् उच्यते तस्मात् सकृत् इन्द्राय मध्यतः गृह्यते द्विः वायवे द्वौ हि सह वरौ अवृणीत मित्रं देवाः अब्रुवन् सोमं राजानं नाम इति सः अब्रवीत् न अहं सर्वस्य वै अहं मित्रम् अस्मि इति अब्रुवन् हनामा एव सः अब्रवीत् वरं वृणैः पयसा एव मे सोमं श्रीणन् इति तस्मात् मैत्रा वरुणमिति मैत्रा वरुणं पयसा श्रीणन्ति तस्मात् पशवः अपेति अक्रामन् मित्रः सन् क्रोधम् अकः इति क्रोधम् इव खलु वै एषः करोति यः सोमेन यजते तस्मात् पशवः अपेति क्रामन्ति यत् मैत्रा वरुणमिति मैत्रा वरुणं पयसा श्रीणाति पशुभिरिति पशुभिः एव तत् मित्र समर्थयतीति समर्थयति पशुभिरिति पशुभिः यजमानं पुरा खलु वा एवं मित्रः अवेति मते
चक्रुषः बसवः क्रमिष्यन्ति इति तस्मात् एवम् अवृणीत वरुणं देवाः अब्रुवन् सोमा राजानं हनाम इति सः अब्रवीत् वरं वृणये मह्यं च करोति यः सोमेन यजते तस्मात् पशवः अपेति क्रामन्ति यदे मैत्रा वरुणमिति मैत्रा वरुणं वयसा सेनादि पशुभिरिति पशुभिः एव तदे मित्रं समर्थयतीति साम् अर्थयति पशुभिरिति पशुभिः यजमानः पुरा खलु वावाजेवां मित्रः अवेत् अपेति पते क्रूरं चक्रुषः बसवः क्रमिष्यन्ति इति वरुणं देवाः अब्रुवन् त्वया अगुंसभुवेत्यगुंसा भुवाः सोमो राजानं हनाम इति सः अब्रवीत् वरं वृणये मह्यं च एव एषः मित्राय च सः लिख्याति इति तस्मात् मैत्रा वरुण इति मैत्रा वरुणः सः गृह्यते तस्मात् राज्ञा राजानम् अगुंसभुवेत्यगुंसा वैश्येन वैश्यं शूद्रेण शूद्रं न वै इदं दिवानानक्तम् आसीत् अव्यावृत्तमित्यव्यावृत्तं ते देवाः मित्रा वरुणाविति मित्रा वरुणौ अब्रुवन् इदं नहावीति वासयतम् इति तौ अब्रूतां वरं वृणावहै एकः एव आवते पूर्वः ग्रहः गृह्याते इति तस्मात् ऐन्द्रवायव इत्येन्द्रवायवः पूर्वः मैत्रा वरुणादिति मैत्रा वरुणाद् गृह्यते प्राणापानाविति प्राणापानौ हि एतौ यत् उपाकस्वन्तर्यामावित्युपागुंस अन्तर्यामौ मित्रः अजनयते वरुणः रात्रिं वै इदं वीति औच्छते यदे मैत्रा वरुण इति मैत्रा वरुणः गृह्यते यष्ट्या इति वि उष्टि यज्ञस्य शिरः ते देवाः अश्विनौ अब्रुवन् भिषजो वै सः इदं यज्ञस्य शिरः प्रतीति दत्तम् इति तौ अब्रूतां वरं वृणवहै ग्रहः एव नौ अत्र अपीति गृह्यताम् इति ताभ्याम् एतम् आश्विनम् अगृह्णन् ततः वै तौ यज्ञस्य शिरः प्रतीति अधत्ताम् यत् आश्विनः गृह्यते यज्ञस्य निष्कृत्य इति निष्कृत्य तौ देवाः अब्रुवन् अपूतौ वै इमौ मनुष्यचराविति मनुष्यचरौ भेषजो इति तस्मात् ब्राह्मणेन भेषजं न कार्यम् अपूतः हि एषः अमेध्यः यः भिषगेतौ बहिष्पवमानेन पवयित्वा ताभ्यामेतम् आश्विनम् अगृह्णन् तस्मात् बहिष्पवमान इति बहिः पवमाने सुते आश्विनः गृह्यते तस्मात् एवं विदुषा महिष्पवमान इति बहिः पवमानः पवित्रं वै सद्यः पवित्रं वै बहिष्पवमान इति बहिः पवमानः आत्मानम् एव पवयते तयोः तेधा वैरज्यं विनीति अदधुः अग्नौ तृतीयम् अप्सिष्टपसो तृतीयम् ब्राह्मणे तृतीयम् तस्मात् उदपात्रमित्युदापात्रम् उपनिधाय ब्राह्मणं दक्षिणतः
कल्याणः శోభాన పాడు మనరే చెలులు నేడే పెళ్లి వేళ నేడే నాగవల్లి ఆడుచు శోభాన పాడు మనరే చెలులు కనక కుచగిరికి కొన బుగలనిద్దరికి గూడె పొంతనము కనకాంబరుడతడు కనక కుచగిరికి కొన బుగలనిద్దరికి గూడె పొంతనము వనజనాభుడతడు వనజలోచనయికి ఘనమైన కంకణము కట్టరి చెరులు వనజనాభుడతడు వనజలోచనయికి ఘనమైన కంకణము కట్టరి చెలులు నేడే పెళ్లి వేళ నేడే నాగవల్లి ఆడుచు శోభాన పాడు మనరే చెలులు నీలవరుడుగతడు నీలకుందలికి చాలుకొని ఇద్దరికి జంట తగును నీలవరుడుగతడు నీలకుందలికి చాలుకొని ఇద్దరికి జంట తగును
చెలులు అలరైన శంకరుడు అతడికి కమ్ము కట్టి ఈ నీల హారతులు ఎత్తరి చెలులు నేడే పెళ్లి వేళ నేడే నాగవల్లి ఆడుచు శోభానమాడు మనరే చెలులు జలధి సాయి అతడు జలధి కన్నెక ఈకే కలిగే నితరికి నొక్క కైవాడము జలధి సాయి అతడు జలధి కన్నెక ఈకే కలిగే నితరికి నొక్క కైవాడము అలరు శ్రీ వెంకటేశుడతడికి మహాలక్ష్మి వెలయగల సిరిదీవెచరి చెలులు అలరు శ్రీ వెంకటేశుడతడికి మహాలక్ష్మి వెలయగల సిరిదీవెచరి చెలులు నేడే పెళ్లి వేళ నేడే నాగవల్లి ఆడుచు శోభానమాడు మనరే చెలులు నేడే పెళ్లి
स्वाहा अन्तरतः प्राणायति प्राणाः यतः खलु वै यज्ञस्य विदधस्येति क्रियते तद् अन्विति यज्ञां रक्षांसि अवेति चरन्ति यद् अरिक्तानि पात्राणि साधयति क्रियमाणं एव तद् रक्षसा अनन्वचारायेत्यनो अवचाराय दक्षिणस्य धानस्य उत्तरस्यामित्युते दरस्यां वर्तन्यां साधयति वाची एव वाचं दधाति येति परिति सेदे यज्ञस्य सन्तत्या इति सन्तत्यै बृहस्पतिः देवानां पुरोहित इति पुरः इतः आसीत् षण्डामर्काविति षण्डामर्कौ असुराणां ब्रह्मण्वन्त इति ब्रह्मण्वन्तः देवाः आसन् ब्रह्मण्वन्त इति ब्रह्मण्वन्तः असुराः ते अन्यः अन्यं न अशक्नुवन् अभिभवितुमित्यभिभवितुं ते देवाः षण्डामर्काविति षण्डामर्कौ वेदे अमृतौ अब्रूताम् वरं वृणावहे ग्रहौ येवानौ अत्र अपीति गृह्येताम् इति ताभ्याम् एतौ शुक्रामंसिनामिति शुक्रामंसिनौ अगृह्णन्नेतः देवाः अभवन् परेति असुराः यस्य एव विदुषः शुक्रामंसिनामिति शुक्रामंसिनौ गृह्येते इति भवति आत्मना परेति दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् ज्योति सर्वं वै पूर्णाहुति सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः तस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि विष्णुप्रचोदयात् स्वाहा आदेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा।